महेश्वर। गुरु साक्षात् परम ब्रह्मा तस्मै श्री गुरुवे नमः। प्रेम से बोलिए श्री जगदम्बा दुर्गा माता की। हरि ओम। यानि कानि च पापानि जन्म जन्मान्तकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे। ओम श्री जगदम्बाय दुर्गा देवी नमः। पुनः प्रदक्षिणां समर्पयामि। आचमन करके हाथ से हरि ओम। साज्यं च वर्तिसंयुक्तं वहिना योजिता मया दीपं गृहाणि देवेशे त्रैलोक्यग्रापयामि। ओम श्री जगदम्बाय दुर्गा देवी नमः। पुनः दीपं दर्शयामि। तदोपरांत पुनः दीपान्ते जलं आचमनीयं समर्पयामि।